प्रजानां भवति माता आयुष्मन्तं करोतु मां चन्द्राभां लक्ष्मीमीशानां सूर्यवाहं श्रेयमीश्वरीं चन्द्रसूर्याग्ने सर्वाभ्यां श्रीमहालक्ष्मीमुपास्महे धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसो धनमिन्द्रो वैन देयसोमम्प्य वसोमम्प्य उदवृत्रः सोमं धनस्य सोमिनो मक्षिन्द्रदासोमि न क्रोधोदनमात्सन्यन्द्रो होनाशुभावतिः भवन्ति कृतं ज्ञानां भक्तानां श्रीजो उक्तं जपे सदा वर्षन्तु देवी भावरि दिवो अभ्यस्य विद्युदा रोहन्तु सर्वबीजान्यव ब्रह्मद्विषो जहि पद्मप्रिये पद्मिनि पद्महस्ते पद्माये पद्मदायदाक्षि विश्वप्रिये विष्णुमनुकूले तत्त्वाद पद्मं मयि सन्निधत्वा या सा पद्मा सां विपुलकटितरीं पद्मपत्रायदाक्षि महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् कात्यायनाय विद्महे कन्यकुमारी धीमहि तन्नो लक्ष्मी प्रचोदयात् जातवेद चेत नवाम शुभम वदाति यतो निरहातृवेदः सनः परुषदति दुर्गान् विश्वानवेव सिन्धुं दुताद्यत्रि रामग्रिवर्णां दमसाज्वन्ति वैरोचीं कृपमले सृष्टां दुर्गां देवी गुंसरणमहं प्रपद्ये सदसितासेनमः अग्ने तम्बर यादव्यो अस्मान् स्वस्य भरत दुर्गान् विश्वा प्रोश्च पृथ्वी बहुलान वर्विभवादोकाय प्रयाय संयोः विश्वानिनो दुर्गः जातवेदसिन्धुन्नावशि अत्रेय त्रिवन्मसानृकाणो अस्माकं बोध्यातरूणां पृतनादितकं सहानमुग्रवग्रयं भयं वरास्तसातु सरः परिषदुर्गान् विश्वाक्षामदेवाद्यग्ने रत्नोषकमेढ्वाच्चहुतादज्ञसदज स्वाञ्चाग्ने सर्वं विप्रयस्व सौख्यं च सौभगमाजस्व को विद्युष्टमिषोरक्कन्दवे इन्द्रविष्णोरसञ्चरीम नागस्य पृष्ठवृचं वस न वैष्णवीलोकहिमालयन्दाम् कार्तिकायनाय विद्महे कन्युकुमारि धीमहि तन्नो प्रचोदयात् ॐ सहस्रशीर्ष पुरुषहस्रद्राक्षसस्वाद हवं विश्वधवृत्तात्यदशसङ्कुलं पुरुष एवेदकं सर्वं यद्भूतं यश्च भजम् उदाम्रतद्रशेषाः यदन्नेरातिरोहते एतावानस्य महिमा अतोऽध्यायाकुश्च पुरुषः अदोऽस्या विश्वभूतानि त्रिवादस्या व्रतन्दिवे त्रिवादोद्धौ दैत्पुरुषः पादोऽस्याभवात्मनः तदो विश्वं यक्रामदु साधनानश्नेभिः तस्माद्विराजाय विराजोऽतिभूषः स जातोऽत्यश्चर पश्चाद्भो मिम्बथो पुनः यत्पुरुषेणाशा देवा यज्ञवतन्वता असन्तोऽस्यासीताद्यं ग्रेष्म यद्भासर्दभिः सत्तास्य सन्नपरिधयः।